अहम सुषमा स्वराज लोकसभाया सदस्यत्वेन निर्वाचितः निश्चय शपे अहम विधिना स्थापितं भारतस्य संविधानं प्रति सत्याम श्रद्धाम निष्ठाम च धारयिष्ये यदहम भारतस्य अन्नताम अखंडताम च रक्षिष्यामि तथा यत् पदं ग्रहीतुम् अहम् उद्यतो अस्मि तस्य कर्तव्यानि श्रद्धापूर्वक निर्वक्ष्यामि। अहम् बांसुरी स्वराजः यः लोकसभाया सदस्यत्वेन निर्वाचितः ईश्वरस्य नामना शपे यद् अहम् विधिना स्थापितं भारतस्य संविधानं प्रति सत्यां श्रद्धां निष्ठां च धारयिष्ये अहम् भारतस्य प्रभुताम् अखंडताम् च अक्षुण रक्षिष्यामि तथा यत् पदं ग्रहीतुम् अहम् उद्यतः अस्मि तस्य कर्तव्यानि श्रद्धापूर्वकं निर्वक्षिष्यामि।